शीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमानित्यं विश्वं नारायणं हरिं विश्वम् एवेदं पुरुषः तद्विश्वम् उपजीवति पतिं विश्वस्य आत्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योति आत्मा नारायण पर नारायण परं ब्रह्म तत्त्वं नारायण परः नारायण परो ध्याता ध्यानं नारायण परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तम् अव्ययं कविं समुद्रेऽन्तन् विश्वशम्भुवं पद्मकोश प्रतीकाशं हृदयं चापि अधोमुखम् अधोनिष्ट्यावितस्त्यान्ते नाभ्याम् उपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततं शिलाभिस्तु लम्बत्याकोशसन्निभं तस्यान्ते सुशिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखा सोग्रभुग्वी भजन्तिष्ठन् आहारमदरकविः तीर्यगूर्ध्वमदः शायी रश्मयस्तस्य सन्तता सन्तापयति स्वं देहम् आपादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः मीलतो यदमध्यस्थात् विद्युल्लेखेव भास्वरा नीवारशोकवत्कन्दी पीताभास्वत्यणुपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र सोऽक्षरः परमस्वराट्